सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां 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 सः चन्द्रमसे नमः। ॐ श्रां
श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ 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 श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः। श्रां श्रीं श्रां सः चन्द्रमसे नमः। ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः।
ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः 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 श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः ॐ श्रां श्रीं श्रां सः चन्द्रमसे नमः श्रां श्रीं श्रां सः चन्द्रमसे नमः